अथ द्विचत्वारिंशोऽध्यायः। श्रीशुक उवाच। अथो व्रजन् राजपथेन माधवः स्त्रियं गृहीताङ्गविलेपभाजनाम् विलोक्य कुब्जां युवतीं वराननाम् पप्रच्छयान्तीं प्रहसन्रसप्रदः का त्वं वरोर्वेतदुहानुलेपनम् कस्याङ्गने वा कथयस्व साधुनः देह्यावयोरङ्गविलेपमुत्तमम् श्रेयस्ततस्ते न चिराद्भविष्यति। सैरन्ध्रुवाच। दास्यस्म्यहं सुन्दरकंससम्मता त्रिवक्रनामा ह्यनुलेपकर्मणि मद्भावितं भोजपतेरतिप्रियम् विना युवां कोऽन्यतमस्तदर्हति। रूपपेशलमाधुर्यहसितालापवीक्षितैः दर्शितात्मा ददौ सान्द्रमुभयोरनुलेपनम् ततस्तावङ्गरागेण स्ववर्णेतरशोभिना सम्प्राप्तपरभागेन शुशुभातेऽनुरञ्जितौ प्रसन्नो भगवान् कुब्जां त्रिवक्रां रुचिराननां ऋज्वीं कर्तुं मनश्चक्रे दर्शयन् दर्शने फलम् पद्भ्यामाक्रम्य प्रपदे द्वयङ्गुल्युत्थानपाणिना प्रगृह्य चुबुकेऽध्यात्ममुदनीनामदच्युतः सा तदर्जुनसमानाङ्गी बृहच्छ्रोणिपयोधरा मुकुन्दस्पर्शनात् सद्यो बभूव प्रमदोत्तमा। ततो रूपगुणौदार्य सम्पन्ना प्राह केशवम् उत्तरीयान्तमाकृष्य स्मयन्ती जातहृच्छया एहि वीर गृहं यामो न त्वां त्यक्तुमिहोत्सहे त्वयोन्मथितचित्तायः प्रसीद पुरुषर्षभ। एवं स्त्रिया याच्यमानः कृष्णो रामस्य पश्यतः मुखं वीक्ष्यानुगानां च प्रहसंस्तामुवाचः एष्यामि ते गृहं सुब्रुः पुंसामादिविकर्षणम् साधितार्थो गृहाणां नः पान्थानां त्वं परायणम् विसृज्य माध्व्यावाण्या तां व्रजन्मार्गे वणिक्पथैः नानोपायनताम्बूलस्रग्गन्धिः साग्रजोर्चितः तद्दर्शनस्मरक्षोभादात्मानं नाविदन् स्त्रियः विस्रस्तवासकबरवलयालेख्यमूर्तयः ततः पौरान् पृच्छमानो धनुष्यस्थानमच्युतः तस्मिन् प्रविष्टो ददृशे धनुरेन्द्रमिवाद्भुतम् पुरुषैर्बहुभिर्गुप्तमर्चितं परमार्द्विमात् वार्यमाणो
करेण वामेन सलीलमुद्धृतम् सज्जं च कृत्वा निमिषेण पश्यताम् नृणां विकृष्य प्रभवञ्जमद्यतो यथेक्षुदण्डं मदकर्युरुक्रमः धनुषो भज्यमानस्य शब्दखं रोदसी दिशः पूरयामासयं श्रुत्वा कंसस्त्रासमुपागमत् तद्रक्षिणः सानुचरः कुपिता आततायिनः गृहीतु कामा आवव्रुर्गृह्यतां बध्यतामिते अथ तान् दुरभिप्रायान् विलोक्य बलकेशवौ क्रुद्धौ धन्वन् आदाय शकले तांश्च जग्नतुः बलं च कंसप्रहितं हत्वा शालामुखात्ततः निष्क्रम्य चेरतुर्हृष्टौ निरीक्ष्य पुरसम्पदः तयोस्तदद्भुतं वीर्यं निशाम्य पुरवासिनः तेजप्रागल्भ्यं रूपं च मेनिरे विबुधोत्तमौ तयोर्विचरतोस्वेरमादित्योस्तमुपेयिवान् कृष्णरामौ वृतो गोपैः पुराच्छकटमीयतुः गोप्यो मुकुन्दविगमे विरहातुराया आशासता शिशरुता मधुपूर्यभूवन् सम्पश्यतां पुरुषभूषणगात्रलक्ष्मीं हित्वेतरान्नुभजतश्च कमेयनं श्रीः अवनिक्ताङ्घ्रियुगलौ भुक्त्वा क्षीरोपसेचनम् ऊषतुस्तां सुखं रात्रिं ज्ञात्वा कंसचिकीर्षितम् कंसस्तु धनुषो भङ्गं रक्षिणां स्वबलस्य च वदं निशम्य गोविन्द रामविक्रीडितं परम् दीर्घप्रजागरो भीतो दुर्निमित्तानि दुर्मतिः बहुन्यचष्टो भयथा मृत्युर्दौत्यकराणि च अदर्शनं स्वशिरसः प्रतिरूपे च सत्यपि असत्यपि द्वितीये च वैरूप्यं ज्योतिषां तथा छिद्रप्रतीतिश्छायायां प्राणघोषानुपश्रुतिः स्वर्णप्रतीतिर्वृक्षेषु स्वपदानामदर्शनम् स्वप्ने प्रेतपरिष्वङ्गः खरयानं विषादनम् यायान्नलदमाल्येकस्तैलाभ्यक्तुदिगम्बरः अन्यानि चेत्थं भूतानि स्वप्नजागरितानि च पश्यन्मरणसन्त्रस्तो निद्रां लेभेन चिन्तया इष्टायां निशिकौरव्य सूर्ये चाद्यः समुत्थिते कारयामास वै कंसो मल्लक्रीडामहोत्सवम् आनर्चुपुरुषारङ्गं तूर्यवैर्यश्च जग्निरे मञ्चाश्चालङ्कृतस्रग्भिः पताकाचैलतोरणैः तेषु पौरा जानपदा ब्रह्मक्षत्रपुरोगमः यथोपजोषं विविशो राजानश्च कृतासनः
कंसपरिवृतो मात्यै राजमञ्च उपाविशत्। मण्डलेश्वरमध्यस्थो हृदयेन विदूयता। वाद्यमानेषु तूर्येषु मल्लतालोत्तरेषु च मल्लास्वलङ्कृता दृप्तः सोपाध्यायः समाविशन्। चाणूरो मुष्टिकः कूटः शलस्तो शल एव च त आसेदुपस्थानं वल्गुवाद्यप्रहर्षितः। नन्दगोपादयो गोपा भोजराजसमाहुतः निवेदितोपायनास्ते एकस्मिन् मञ्च आविशन्। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे मल्लरङ्गोपवर्णनं नाम 42 अध्यायः।